ಅಸಂಭವೀಯ ಸಹ ಪ್ರತಿಪಾದ್ಯತೆ ಇದು ಬಹವಃ ದೋಷಾಃ ಪ್ರತಿಪಾದಿತಾಃ ತತ್ ಸಮಾಧಾನ ಸೂತ್ರಾಣಿ ಅಸ್ಮಾಭಿಃ ಆಲೋಚ್ಯಮಾನಾನಿ ಸಂತಿ. ತತ್ರ ಆದೌ ಪ್ರಥಮಂ ಸೂತ್ರಂ ದೃಷ್ಟಂ ವಿಧಿನಾತ್ಯೇಕವಾಕ್ಯತ್ವಾತ್ ಸ್ತುತ್ಯರ್ಥೇನ ವಿಧೀನಾಂ ಶುಭು. ವಿಧಿ ಸೂತ್ರೇಣ ಏಕವಾಕ್ಯತಾ ಭವತಿ ಅರ್ಥವಾದಾನಾಂ. ತತ್ರ ವಿಧಿನಾ ಯಃ ಅರ್ಥಃ ವಿಧೀಯತೆ ತಸ್ಮಿನ್ ಬೋಧ್ಯತೆ ಯತ್ ಕರ್ಮ ವಿಧೀಯತೆ ತಸ್ಮಿನ್ ಕರ್ಮಣಿ ಪ್ರವರ್ತಕತ್ವಂ ಅರ್ಥವಾದಾನಾಂ. ಪ್ರಸಂಜ ಪ್ರವರ್ತಕತ್ವಂ ಚೇತ್ ವಿಧೀಯಮಾನಸ್ಯ ಅರ್ಥಸ್ಯ ಸ್ತುತ್ಯ ಸ್ತುತ್ಯ ಲೋಭಿತಃ ದೋಷಃ ತಸ್ಮಿನ್ ಕರ್ಮಣಿ ಪ್ರವರ್ತತೆ ಇತ್ಯತಃ ಪ್ರಥಮ ಸೂತ್ರಂ ಏಕವಾಚಕತ್ವಾತ್ ಅರ್ಥವಾದ ಸೂತ್ರಾಣಾಂ ಪ್ರಾಮಾಣ್ಯಂ ದ್ವಿತೀಯಂ ತೃತೀಯಂ ಚ ಸಾಂಪ್ರದಾಯಿಕಂ. ಕ್ವಚಿದಪಿ ವಿರೋಧಃ ದೃಶ್ಯತೆ ಖಲು ಚೇತ್ ಕಶ್ಚನ ವಿರೋಧಃ ಅಸ್ತಿ ಚೇದಪಿ ತದ್ ವರ್ಜನೀಯಂ ನಿಯಮ ಪುರಸ್ಸರಂ ಕ್ರಿಯತೆ ಅಧ್ಯಯನಾದಿ ಅಧ್ಯಯನಾದಿಕಂ ವಿಷಾ ತದರಾಪಿ ಅಧ್ಯಯನ ನಿಷೇಧಃ ಕಥಿ ದೃಶ್ಯತೆ ಅನಧ್ಯಾಯಃ ಯೇಷು ಅಧ್ಯಯನಂ ನ ಕ್ರಿಯತೆ ಇತಿ ಸಂಪ್ರದಾಯ ಸಿದ್ಧಂ ಯಥಾ ತದತ್ರಾಪಿ ದ್ರಷ್ಟವ್ಯಂ. ಏವಂ ಅಪ್ರಾಪ್ತಾ ಜನೋಪತಿ ಪ್ರಯೋಗೇ ವಿರೋಧಿಸ್ಯ ಸ್ತೇಯಂ ಮನಃ ಅಂತವಾದಿವಾಗಿತ್ಯತ್ರ ನಕಿಂಚಿತ್ ಕರ್ತವ್ಯತ್ವೇನ ಉಪದಿಶ್ಯತೆ ಅರ್ಥವಾದೇನ ಶಬ್ದಾರ್ಥ ಉಚ್ಯತೆ ಮನಃ ಸ್ತೇಯಂ ಇತ್ಯೇ ಉಚ್ಯತೆ ತಾವತಾ ವಿರೋಧ ಅನುಭವತಿ ಪ್ರಯೋಗೇ ವಿರೋಧ ಇತಿ ಅದ್ಯಾಪಿ ಸ್ವಯಂ ನಿಶ್ಚಿತತೆಯ ದ್ರಷ್ಟವ್ಯ. ಕ್ವಚಿತ್ ಅನ್ಯ ಪದಾರ್ಥಸ್ಯ ಸ್ಥಿತಿ ಕ್ರಿಯತೆ ಖಲು ವೇದಸ್ಯ ಶಾಖಯೋ ಆಕರ್ಷಣ ಮಿತ್ರ ವಿಧೀಯತೆ ಕರ್ಷಣ ಮಿತ್ರ ವಿಧೀಯತೆ ಸರ್ ಅಪಾಂ ಸ್ತುತ್ಯ ಕಿಂ ಪ್ರಯೋಜನ ಈ ಪ್ರಶ್ನೆ ಏನು ಸಮಾಧಿ ದರ್ಶಿತ ಆಸೀತ್ ಅಧ್ಯಯ ಉತ್ಪನ್ನತ್ವಾತ್ ಅಪಾಂ ಪಾಪಶನ ಕಿಂ ಶಮನಕರ್ತೃತ್ವ ಅಸ್ತಿ ತತ್ ಕಾರಣತ್ವಾತ್ ಏಕಶಾಖಾನಾಂ ಅವಕಾನಾಂಚ ತಾದೃಶಃ ಪ್ರಭಾವಃ ಭವತಿ ಇತಿ ಪ್ರತಿಪಾದಿತಂ ಗುಣವಾದಸ್ತು ವಿಚಿತ್ರ. ತತ್ರೈವ ಬಹೂನಾಂ ದೋಷಾಣಾಂ ಸಮಾಧಾನಂ ಕೃತಂ ಆಸೀತ್ ಸೌರೋದಿ ದ್ವಿದ್ರೋದಿ ತಂದ್ರಸ್ಯ ಪ್ರದತ್ವಂ ಪ್ರಜಾಪತಿ ಆತ್ಮನವಪಾಂ ಉದಕ್ಷಿತತ್ ಇತ್ಯಾದಿ. ಏವಕ್ತ್ವಾ ವತ್ಸುತಃ ಈದೃಶಂ ಫಲಂ ಭವತು ವಾ ಮವ ಈದೃಶ ಫಲ ಪ್ರದತ್ವೇನ ಸ್ತುತಿಃ ಅಸ್ಮಭಿಃ ಕ್ರಿಯತೆ ಸಾ ಸ್ತುತಿಃ ನ ಸಂಭವತಿ ಇತ್ಯಂತ ನಾಸ್ತಿ. ಸ್ತುತಿಃ ಅಸ್ಮದಧೀನಾ ಭವತಿ ಅಸ್ಮಭಿಃ ಸ್ತುತಿಃ ಕ್ರಿಯತೆ ಸ್ತುತಿರಪಿ ನ ಸಂಭವತಿ ಇತ್ಯು ವಕ್ತುಂ ನ ಶಕ್ಯತೆ. ಸ್ತುತಿರಪಿ ನ ಸಂಭವತಿ ಇತ್ಯು ವಕ್ತುಂ ನ ಶಕ್ಯತೆ ಇತ್ಯುಕ್ತಂ.
सुखिस्तु अवश्यं सम्भवति इति उक्तम्। किञ्च तर्हि शब्दार्थोऽपि किमर्थं मनस्य स्थेनं मनः इति तेन तेन व्यवहारः क्रियते, अथवा वाचः अन्ततवादित्वं वा किमर्थम् उच्यते इति तत्र कारणम् अन्यदपि उच्यते सम्प्रति। रूपात् प्रायात् मनसः स्थेन च व्यवहारः किमर्थं कृतः इति चेत् तत् रूपात् स्वरूपमस्ति, स्वरूपमस्ति तेन चेत् स्वरूपं तादृश उत्सव वाचः उत्सर्गतः अनृतवादित्वमस्ति, सः उत्सर्गात् हेतोः तथा प्रयोगः क्रियते। तत्र सूत्रं रूपात् प्रायात् हिरण्यं हस्ते भवति अथ गृह्णाति इत्येतं विधिं स्तोतुम् अयम् अर्थवादः उच्यते। नाम हिरण्यग्रहणं हिरण्यधारणं क्व कर्तव्यम् इति विषये अयम् अर्थवादः तत्र हस्ते एव इत्यर्थं मनः स्थेनं वाक् अनृतवादिनी इत्युच्यते। वाचस्य हिरण्यधारणम् इति चेत् किम् आभरणद्रव्येण अन्यत्र धारणं भवेत्, तत्र तयोः निन्दापि कीदृशी अस्ति इति चेत् हिरण्यधारणस्य हस्ते प्रशस्तत्वद्योतनाय इत्येतं विधिं स्तोतुम् अयम् अर्थवादः, यथा लोके किं ऋषिणा देवदत्त एव पूजयितव्यः इत्यत्र देवदत्तः ऋषिणा ऋषिर्देवदत्तेन पूज्यः इत्यपेक्षया ऋषिणापि देवदत्तः पूज्यः इति उच्यते चेत् ऋषेः निन्दित्वं प्रतिपादनीयम् इति न, ऋषिः न पूजनीयः इति सम्बोधनाय न, देवदत्तः प्रशस्तः ऋषिणापि पूजयितुं योग्यः इति यथा देवदत्तपूजा गम्यते पूजाबोधनार्थं तादृशप्रयोगः, एवम् अत्रापि हिरण्यधारणस्य हस्ते प्रशस्तप्रद्योतमाय अन्येषां विद्या क्रियते। यथा लोके किं ऋषिणा देवदत्त एव पूजयितव्यः इत्यत्र देवदत्तपूजां स्तोतुमेव औदासीन्यौ ऋषौ उपन्यस्यते। ऋषेः पूजिता मा भूत् इति वदन तत्र ऋषेः ऋषिणापि देवदत्तपूजनीयः इति ऋषिकर्तकदेवदत्तकर्मिका पूजा उच्यते इति मनसः तेन रूपे ग्रहणं हस्ते कर्तव्यम् इति उच्यते, उपनिष्यते उक्तोपि निर्वाचनगुणारूपेण द्रष्टव्यः कथं तेनाः प्रच्छन्नरूपाः एवं मनोति, प्रच्छन्नरूपत्वम् अत्र गुणः तेनाः अन्यैः यथा न दृश्यन्ते गुप्ताः भवन्ति प्रच्छन्नतया आगच्छन्ति, रूपमपि तादृशं स्यात् अन्यैः द्रष्टुम् अशक्यम् अथवा रूपान्तरं धृत्वा आगच्छन्ति, तर्हि तत् स्वरूपज्ञानं न भवति। एवं मनसः अपि प्रच्छन्नत्वम् अस्ति, वाचा किञ्चित् भाषते चेदपि तस्य मनसि किम् अस्ति इति वयं न जानीमः, प्रयोक्तैव जानाति। अतः यथा स्तेनाः प्रच्छन्नरूपः स्तेनदृष्टं प्रच्छन्नत्वं प्रच्छन्नरूपत्वं गुणं प्रचन्नरूपत्वाख्यं गुणं तत् सादृश्यात् मनसि आरोप्य लाक्षणिकः व्यवहारः स्तेन मनः, यथा जाड्यः गौः नाम कश्चन जडः अस्ति इति चेत्
तस्मिन् पशुत्वमारोपिते यथा पशुः तूष्णीम् उपविशति एवमेव तूष्णीम् उपविशति न पठसि। वस्तुतः पशुत्वलक्षणं पशुत्वरूपधर्मः तस्मिन् न भवति, किन्तु लक्षणया तन्निष्ठगुणारोपः गौणप्रयोगः यथा क्रियते एवमत्रापि प्रच्छन्नरूपत्वं यद् यत् स्थेनेषु वर्तते तं गुणम् अत्र आरोप्य तेन मनः इति व्यवहारः गुणारोपात्। एवं रूपादित्यस्य नाम रूपत्वम् आरोप्य तेन मनः इति प्रयोगः, रूपात् प्रायादिति द्वितीयः हेतुः, प्रायादिति वाचि योजनीयः, प्रायेण वाक् अदितं वक्ति इति प्रायिकत्वं तत्र गुणः, वाग्निष्ठं प्रायशः अदितवादित्वम् आरोप्य तद्रूपत्वं वाचः उच्यते। प्रायेण वाक् अदितं वक्ति इति प्रायिकत्वं तत्र गुणः, हस्तस्तु न प्रच्छन्नः आपि अदितवपुरः, हस्तः प्रच्छन्नः नास्ति सर्वैः द्रष्टुं शक्यः, अन्ततबहुलः अन्ततवादी इत्यपि नास्ति, अतः हस्ते हिरणिधारणं प्रशस्तमिति स्तूयते। अतः स्त्रीणं मनः अन्ततवादिनी वा इत्यत्र प्रतिषेधशास्त्रेण विरोधः इति शास्त्रविरोधः यः आपादितः सः एवं परिहरणीयः भवति। एवं व्याख्यायमाने तावत् इदं तु न कश्चिदपि अत्र न कश्चिदपि विप्रतिपद्यते हस्तः प्रच्छन्नः इति वा हस्तः प्रायेण अन्तितं वर्ति इति न कोऽपि वदति, मनसः प्रच्छन्नरूपत्वमस्ति इत्यपि अङ्गीकुर्वन्ति सर्वेभ्यः। शास्त्रविरोधः एवं परिहरणीयः, शास्त्रदृष्टविरोधाच्च इत्यत्र ये के दोषाः आपादिताः तेषां समाधिः क्रमेण दृश्यमाना अस्ति। तत्र प्रश्नतः सेनुमनः कृतवादिनीवागत्यस्य रूपात् प्रायात् इत्यनेन तन्निष्ठगुणारोपेण योजना कार्या इति। द्वितीयं सूत्रं दूरभूयस्त्वात्, तत्र दृष्टविरोधः उक्तः तस्मात् धूम एव अग्नेर्दिवादृशे नार्चिः, तस्मादर्चिरेव अग्नेर्नक्तं दृशे न धूमः। तत्र अग्नेः अर्चिषः दर्शनम् अहनि नैव भवति इत्युक्तं, नैव भवति इति तु नास्ति खलु, दर्शनं भवत्येव, किन्तु यत्र दर्शनं भवति तत्रापि वेदः वदति नाम ब्राह्मणं वदति धूम एव अग्नेर्दिवादिदशे नार्चिः इति निषेधः दृष्टविरोधः अस्ति इति। तत्रोच्यते इदं ब्राह्मणं तु किमर्थम् आगतमिति चेत् सायं प्रातस्य अग्निहोत्रे ये आहुतिः विधीयते तयोः आहुत्योः श्रुत्यर्थमयम् अपवादः, अग्निर्ज्योतिर्ज्योतिरग्निस्वाहेति सायनजिहोति, सूर्योज्योतिर्ज्योतिस्वाहेति प्रातः। किमर्थं प्रातः सूर्याय आहुतिर्दीयते रात्रौ अग्नेर्दीयते इत्यत्र कारणतया इदम् उच्यते, यस्मात् अर्चिः दिवा न दृश्यते। अर्चिः नाम अर्चिरूपत्वेन यः अग्निः सः दिवा न दृश्यते। तस्मात् अर्चिः दिवा न दृश्यते। तत्र सूर्यमन्त्रः एव प्रातः प्रयोक्तव्यः। एवं रात्रौ धूमो न दृश्यते अर्चिरेव दृश्यते इति अतः नाम अहनि अग्नेरदर्शनात् अग्नेर्होमो न कार्यः सूर्यहोमकार्यः, रात्रौ अग्नेरेव दर्शनात् अग्नेर्होमकार्यः, यस्मात् रात्रौ अर्चिरेव दृश्यते तस्मात् अग्निमन्त्रः रात्रौ प्रयोक्तव्यः इत्येवं द्वयोर्मन्त्रयोः स्थितिः। किन्तु स्तुत्यर्थं किमुक्तं न दृश्यते इत्युक्तं खलु इति चेत् धूमार्चिषोः अदर्शम् उपन्यासस्तु दूरभूयस्त्वगुणनिमित्तः,
सामान्यतः अत्यन्तं न दृश्यते इति नोच्यते भोः, किन्तु तति दूरे दूराद्विदेशात् धूमदर्शनं भवति अहनि क्रोशादनन्तरमपि क्वचित् बह्निः जायते, बह्निः दृश्यते, अतः एतत् कथं ज्ञायते? उपरि धूमदर्शनात् किञ्चित् दहति तत्र इति ज्ञानं भवितुमर्हति। तर्हि धूमः दृश्यते चेत् तर्हि अग्निरपि द्रष्टुं शक्यः खलु इति चेत् न भवति। परितः विद्यमानेन अक्षिषः दर्शनं भवति चेत् दूरतः अक्षिषः दर्शनं न भवति, अभिभवः भवति प्रकाशेन इत्यतः दूरात् अक्षिषः दर्शनं न भवति, किन्तु दूरात् धूमदर्शनं भवति। एवं रात्रौ अग्ने समीपं यः उपविष्टः तेन तु धूमोऽपि दृश्यते, किन्तु दूरस्थितेन पुरुषेण अग्निदर्शनमेव शक्यं, न तु धूमदर्शनं। तत्रापि रात्रौ धूमस्य नीलरूपत्वमस्ति तद्वद्भानात् अभिभवः भवति। अतः दूरभूयस्तु गुणनिमित्तः गुणनिमित्तात् हेतोः एवम् उच्यते, तत्र विरोधः नास्ति। अत्र तु न कश्चिदेवं वक्तुं शक्नोति दूरतः अपि रात्रौ धूमः मया दृश्यते, सः कदाचित् सशक्तः अथवा तस्य तत् यावता यस्मः दृश्यते तद्दूरं न, इतोपि दूरं गन्तव्यं, तत्रापि अग्नेः दर्शनं भवति। अतः दूरभूयस्त्वं भूयसि दूरेपि अग्नेः दर्शनं भवति रात्रौ, एवम् अहनि धूमस्य दर्शनं भवति। दूरे दूरात् प्रदेशात् अहनि अक्षिषः दर्शनं न भवति, रात्रौ धूमस्य दर्शनं न भवति इति यः अर्थवादः सः समीचीनः एव अस्ति। तेनोक्तस्य अर्थस्य दृष्टविरोधः लोकतः विरोधः इति वक्तुं न शक्यते। धूमार्चिषोर्दर्शनोपन्यासस्तु दूरभूयस्तु गुणनिमित्तः, भूयसि हि दूरे पर्वताग्रे वृक्षादयोऽपि न विस्पष्टं दृश्यन्ते, किन्तु तृणसादृश्येन तेषां दर्शनाभासः एव। तद्वदत्रापि यदपि अन्यद्दृष्टविरोधादुदे विरोधाय उदाहृतं, न चैतद्विद्मो वयं ब्राह्मणास्मास्मो अब्राह्मणः इत्यत्रोक्तम्। अतः दूरतः धूमस्यैव दर्शनात् अहनि रात्रौ अग्नेरेव दर्शनात् श्रुतेः यः अर्थः सः लोकविरुद्धः अर्थः इति नास्ति, दूरे सति सः अर्थः अवगन्तव्यः कदाचित् उच्यते। तत्रैव उक्तं न चैतद्विद्मो वयं ब्राह्मणा वा स्म अब्राह्मणा वा, तत् कथं भूतमर्हति? आत्मनः तु तत् ज्ञानं भवत्येव, ब्राह्मणो वा अब्राह्मणः वा इति ज्ञानं जायते खलु, तर्हि अन्यो वा न जानीय, वयम् अहङ्कारास्पदपुरुषः यः अस्ति स तु जानात्येव, किन्तु स एव वदति वयं ब्राह्मणा वा अब्राह्मणा वा न जानीमः इति सर्वं कथं स्यात्? अतः ईदृशार्थप्रतिपादकत्वात् अर्थवादानां प्रामाण्यम् इति आशङ्का या प्रतिपादिता अत्र उत्तरम् उच्यते, व्यपराधात् कर्तुश्च पुत्रदर्शन। प्रवरे प्रव्रियमाणे ब्रूयाद्देव पितरः इत्यस्य विधेः स्थावकः अयम् अर्थवादः। याकाशत् इष्टिः वा पशुबन्धो वा सोमनामको वा यागः क्रियते चेत् तत्र प्रवरप्रयोगः कर्तव्यः, अयं यजते अयं याजते इति रीत्या। सामान्यतः सर्वत्र यजमानस्य प्रवरं भवति, यदा क्षत्रियः यजते तदानीं यः पुरोहितः तत्र याचयति तस्य प्रवरस्य कथनं कर्तव्यम्, क्षत्रियादीनां यदा यागः भवति तदानीम् इति। तत्र
ईदृशः अहम् अस्मिन् गोत्रे उत्पन्नः इति तत्र विद्यमानः मन्त्रः देवाः पितरः इति। किमर्थं देवाः पितरः इति उच्यते? वस्तुतः तव पिता कः इति पितृनाम वक्तव्यम्। किमर्थं देवाः पितरः इत्युच्यते इति मन्त्रस्य अर्थवादः तावतः। किमर्थं तथा उच्यते इति चेत् व्यपराधात् क्रियाः यदा अपराधः भवति तदानीम् अयं कीदृशः इति स्वयमपि न जानन्ति, यतोहि ताः एव जानन्ति। तथा सति प्रख्यातिः अस्मिन् कुले उत्पन्नः इति चेदपि वस्तुतः सः ब्राह्मणो वा अब्राह्मणो वा इति निश्चयः स्वेनापि कर्तुं शक्यः, यतः कथं सः जानाति? शीलाः सर्वाः भवन्ति इति तु स्थिरं, शीलयुक्ताः स्त्रियः भवन्ति इति, किन्तु किम् अस्मद्दृष्ट्यैव सर्वं निश्चेतुं न शक्यते। कदाचित् कश्चन अपराधः जातः, सः अस्माभिरज्ञातोऽपि स्यात् इति हेतोः मानुषयोनेः कारणस्य पितुः उपन्यासम् अकृत्वा देवाः पितरः इत्युच्यते। यदा देवाः पितरः भवति तद् तेभ्यः उत्पन्नोऽहं भूतः भविष्यामि इति धिया। यदि यजमानः देवाः पितरः इत्यादि मन्त्रेण प्रवरम् अनुमन्त्रयेत् तदानीं ब्राह्मणोऽपि ब्राह्मणो भवेत् इति अनुमन्त्रणस्य स्तुतिः। न चैतद्विद्मः इत्येतद् अज्ञानवचनं दुर्ज्ञानत्वगुणेन तत्र प्रयुज्यते, तन्नैव दुर्ज्ञेयं, सुगमं नास्ति। यत्र स्त्रियाः अपराधः भवति तत्र कर्तुः उत्पादयितुः जारस्यापि पुत्रौ दृश्यते। उपपतिः जारशब्देन उच्यते, उत्पादयितुः जारापि पुत्रोत्पत्ति दृश्यते इति। तर्हि पुत्रः कीदृशः इति पुत्रः स्वयं वेत्तुं न प्रभवति, अतः पत्युपपत्योः उभयोः पुत्रदर्शनात् स्वकीयजन्म कीदृशम् इति दुर्ज्ञानम्। अनेन अभिप्रायेण प्रयुक्तत्वात् नास्ति तत्र दृष्टविरोधः। तर्हि किम् आत्मनि विश्वासाभावेनैव सर्वोपि प्रयुज्यते वा कीदृशं मन्त्रम् इति चेत्, भो एतावता स्वयं सः अब्राह्मणः कुले दोषः अस्ति इति प्रतिपादने तस्य यत्नः नास्ति, किन्तु कश्चित् दोषयुक्तोऽपि पुरुषः प्रायश्चित्ताद्यनन्तरं यदा यजते तदानीम् अनेन मन्त्रेण तस्मिन् ब्राह्मण्यं जायते, ब्राह्मणोऽपि ब्राह्मणो भवति इति बोधनार्थमर्थवादः न एतावता यो यजते तत्र एषः क्लेशः भवति इत्यादि। न हि तत्र दृश्यमानं स्वब्राह्मण्यम् अपवदितुं न चेतद्मः इत्युपन्निष्टम्। यथा ऋषेः पूज्यत्ववारणार्थं देवदत्तपूज्यः इति न, देवदत्तस्य अर्हता द्योतनायैव ऋषिणा देवदत्तपूजितव्यः इति, एतावता एतत् निन्द्यते, तत् पूजनीयमित्यतः औदासीन्यं प्रकट्यते इति वदति। अत्र अज्ञानप्रदर्शनमपि कीदृशम् इति चेत् प्रवरस्थापकस्य मन्त्रस्य माहात्म्यबोधनायैव न एतावता स्वब्राह्मण्यम् अपगच्छति अपवदति इति नासः। न हि तत्र दृश्यमानं स्वब्राह्मण्यम् अपवदितुं प्रदेशः इति प्रदिष्टं यदपि इति। यदपि शास्त्रीयदर्शनविरोधाय उदाहृतं कोहितत्वेन यद्यमुष्मिन् लोके अस्ति वा न वा, शास्त्रदृष्टविरोधात् चेत् दृष्टविरोधः दृष्टः तस्मादग्नेर् तस्माद् धूम एव अग्नेर्दृशे इति दृष्टविरोधस्य परिहारः कृतः। शास्त्रदृष्टविरोधः इति न चेत्
अधीरुद्धो वयं ब्राह्मणास्मो वा ब्राह्मणवा इति। पुनरपि अन्योपि विरोधः अस्ति, कोऽपि तद्वेदैर्ति मुष्मिन् लोके अस्ति वा न वा, ज्योतिष्टोमेन श्रुतं स्वर्गाख्यं फलम् इति, शास्त्रेण यत्र फलमुच्यते तदपि अस्ति वा न वा इति संशयः भवति इति आशङ्का। तस्याः उत्तरम् आकालिकेऽपि सा इति सूत्रेण क्रियते, किन्तु अकालिकेऽपि सा अकाले यत् फलं जायते तद्विषयिणी इच्छा आकालिकेऽपि सा भवति वा न वा इति सूत्रात् सह। तद्वत् इदानीमपि भोजनस्य पाठस्य अयम् अकालः, रात्रिः 9 वादनं जातम् इति भवति। अत्र समाप्तिं कुर्मः, श्वः अग्रे नेष्यामः आकालिकेऽप्सा इति सूत्रकर्त्र्य इति अत्र पाठं चिन्तनम् उपसंहर। यस्य निःश्वसितं वेदाः यो वेदेभ्योक्षितं जगति विभुवेतमहं वन्दे विद्यादीर्थम्। ॐ शान्ति शान्ति शान्तिः, हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।